प्रियप्रेक्षकाः योगचर्चाविषयः एव अत्र वयं चर्चां कुर्मः। अत्र त्रिग्रहयोगविषयः एव अस्माकं चर्चाविषये आगच्छति। अत्र त्रिग्रहयोगे आदित्यकुजशुक्रयोगः कीदृशः भवति? नयनादुरकुलीनसुभगो वात्सल्यसंयुतो मनुजः भृगुभौमदिवसनाथैः सह स्थितैः स्यात् विभवयुक्तः। अत्र योगफलनिरूपणे योगकर्तुः त्रिग्रहयोगकर्तुः विषये सुशुभ अशुभ मिश्रफलानि एव अस्माद् योगात् अवगन्तुं शक्यते। योगेऽस्मिन् यः जनः अस्ति सः नरः नयनादुरः भवति, सः नयनेन आदुरः भवति, सः नेत्ररोगेण पीडितः भवति इत्यर्थः नयनादुरस्य इत्यस्य। पुनश्च सः कुलीनः भवति, सः उन्नतकुलजातः भवति, सः कुलश्रेष्ठः भवति इत्यर्थः। सः सुभगः भवति, सः सौभाग्ययुक्तः भवति इत्यर्थः। सः वात्सल्येन युक्तः भवति, सः परुषवचसा अन्यान् पीडयति इत्यर्थः। सः विभवैः युक्तः भवति, सः धनादि सम्पदा युक्तः भवति इत्यर्थः। धन्यवादः।